स्वागतं व्याहरामि। अद्य अस्माकम् आलोचनविषयः भवति साङ्ख्यदर्शनम्। अद्य अस्माभिः अस्मिन् वर्गे साङ्ख्यदर्शने गुणत्रयं, गुणत्रयस्य स्वरूपं, किञ्च साङ्ख्यदर्शने सृष्टिविचारः मुख्यतः एतद् विषयद्वयम् आधारीकृत्य अस्माकम् आलोचनं प्रवर्तते। अयं च 47,अधिक-300 संख्याकः यः वर्गः वर्तते तत्र भारतीयदर्शनं। तत्र प्रथमं यत् पुस्तकं, तस्मिन् पुस्तके आदिमाः 4 पाठाः साङ्ख्यदर्शनविषयकाः। अस्मिन् पाठे द्वितीयपाठांशः किञ्च तृतीयः पाठः अस्माभिः आलोचितो भवतः। अत्र वयं किं ज्ञातुं शक्नुमः? गुणत्रयस्वरूपं, किञ्च साङ्ख्यदर्शनसम्बद्धाः केचन मुख्यविषयाः, साङ्ख्यदर्शने सृष्टिविचारः, साङ्ख्यदर्शने सृष्टिक्रमः, किञ्च व्यक्ताव्यक्तयोः साधर्म्यवैधर्म्ये। एते 5 विषयाः अस्माभिः यथासमयं यथासामर्थ्यम् आलोचयितुम् इष्यते। पूर्वस्मिन् वर्गे अस्माभिः किम् अधीतम्? अस्माभिः ज्ञातं यद् भारतीयदर्शनप्रस्थाने 6 आस्तिकदर्शनानि सन्ति। तेषु आस्तिकदर्शनेषु साङ्ख्यदर्शनं। साङ्ख्यदर्शने प्रकृतिः, पुरुषः इति मूलं तत्त्वद्वयम्। अनयोः तत्त्वयोः प्रकृतिः तावत् जडतत्त्वं, पुरुषश्च चेतनतत्त्वं। बहिः यद्यदेव जडं दृश्यते सर्वं प्रकृतिः, प्रकृतेश्च कार्यं। वयं पुरुषाः चेतनाः। साङ्ख्यदर्शने 25 तत्त्वानि अङ्गीकृतानि। पुरुषः, प्रकृतिः, महत्तत्त्वम्, अहङ्कारः, 5 तन्मात्राणि, 11 इन्द्रियाणि, 5 महाभूतानि च। एतत् पूर्वस्मिन् वर्गे ज्ञातं। साङ्ख्यदर्शने यः चेतनः पुरुषः भवति सः द्रष्टा, परन्तु अकर्ता। द्रष्टृत्वात् अकर्तृत्वाच्च साक्षी, कैवल्ययुतत्वात् केवलः, किञ्च उदासीनः मध्यस्थः। पुरुषः न एकः, पुरुषाः बहवः। पुरुषस्य कथं बन्धः, कथं वा मोक्षः इति प्रसङ्गे अस्माभिः उक्तं यत् बुद्ध्या सह पुरुषस्य अभेद अभिमानवशात् पुरुषस्य बन्धः भवति। वस्तुतस्तु बुद्ध्या सह पुरुषस्य अभेदः न सम्भवति। अयं भ्रमभूतः अभिमानः, तस्माच्च बन्धः। यदा बुद्धेः पुरुषस्य च पार्थक्यज्ञानं भवति, यच्च शास्त्रे सत्त्वपुरुषान्यता ख्यातिः इति उच्यते, यदा तदुत्पद्यते तदा दुःखध्वंसरूपा मुक्तिः भवति। एतत् अस्माभिः पूर्वस्मिन् वर्गे पूर्व आलोचनसूत्रत्वेन इदानीम् अस्माभिः गृहीतम्। एतदाधारीकृत्य वयम् अग्रे प्रवर्तामहे। पश्यामः अग्रे किम्। अस्माभिः ज्ञातं यत् प्रकृतिः नाम का इति चेत् गुणत्रयसाम्यावस्था। सत्वं, रजः, तमः इति गुणत्रयं। गुणत्रयस्य साम्यावस्था हि प्रकृतिः। का नाम साम्यावस्था? यदा सत्वगुणस्य, रजोगुणस्य, तमोगुणस्य च अनुपातः समानः भवति। 1:1:1 एवं समानः अनुपातः भवति,
सा अवस्था भवति प्रकृतिः। अतः गुणत्रय साम्यावस्था प्रकृतिः इति उच्यते। यदा च वैषम्यं भवति तदा सृष्टिः भवति इति पूर्वस्मिन् वर्गे अस्माभिः आलोचितम्। ननु एतेषां गुणानां किं तावत् स्वरूपम् इति चेदुच्यते। एतेषां स्वरूपं तावत् प्रीत्यप्रीति विषादात्मकत्वम्। तत्र प्रीतिः नाम सुखम्, सत्त्वगुणः भवति सुखस्वरूपः, अप्रीतिः नाम दुःखम्, रजोगुणः भवति दुःखस्वरूपः, विषादः भवति तमोगुणस्य स्वरूपम्। इदानीम् एतत् न चिन्तनीयं यत् दुःखाभावः सुखमिति अथवा सुखाभावः दुःखमिति, यतः प्रीत्यप्रीतिविषादात्मकत्वं तत्र आत्मपदं व्याहृतम्। आत्मपदेन न अभावः किन्तु भावः निर्दिष्टः। अतः प्रीतिः अप्रीतिः विषादः एते भावस्वरूपाः। एवं सत्त्वगुणः सुखस्वरूपः भवति, रजोगुणः दुःखस्वरूपः भवति, तमोगुणश्च विषादस्वरूपः भवति। ननु एतेषां गुणानां किं तावत् प्रयोजनं, किम् एतेषां गुणानां कार्यम् इति चेदुच्यते। कार्यत्रयं प्रकाशः प्रवृत्तिः नियमश्च। सत्त्वगुणस्य कार्यं भवति प्रकाशः, सत्त्वगुणं प्रकाशयति। रजोगुणस्य स्वरूपं तावत्, रजोगुणस्य प्रयोजनं तावत् प्रवृत्तिः प्रवर्तनं। रजोगुणः प्रवृत्तिं साधयति। तमोगुणस्य प्रयोजनं तावत् नियमनं, नियमः। तर्हि सत्त्वगुणः प्रकाशयति, रजोगुणः प्रवर्तयति, तमोगुणश्च नियमयति। एवं गुणत्रयस्य प्रयोजनं भवति। किञ्च कीदृशः व्यापारः भवति एतेषां गुणानाम् इति चेदुच्यते, अथवा कीदृशी वृत्तिः भवति एतेषां गुणानाम् इति चेदुच्यते। अन्योन्याभिभव आश्रय जनन मिथुनवृत्तयः। तत्र द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति नियमेन वृत्तिपदस्य प्रत्येकम् एव ग्रहणं भवति। अतः गुणाः कीदृशाः इति चेत् अन्योन्य अभिभववृत्तयः, अन्योन्य आश्रयवृत्तयः, अन्योन्य जननवृत्तयः, अन्योन्य मिथुनवृत्तयश्च। अन्योन्य अभिभववृत्तयः नाम वृत्तयः इत्यस्य कः अर्थः? एवं यदा उत्पत्तिः भवति गुणवैषम्यकारणात्, पुरुषसान्निध्यकारणात्, तदा एकः गुणः अपरगुणद्वयम् अभिभवति। एवं सत्त्वगुणः यदा रजोगुणं तमोगुणं च अभिभूय प्रवर्तते तदा शान्तावृत्तिः भवति। यदा च रजोगुणः सत्त्वगुणं तमोगुणं च अभिभूय प्रवर्तते तदा घोरावृत्तिः भवति। यदा च तमोगुणः सत्त्वगुणं रजोगुणं च अभिभूय प्रवर्तते तदा मूढवृत्तिः भवति। एवं एकः गुणः अपरगुणद्वयम् अभिभूय प्रवर्तते, परन्तु गुणत्रयमेव प्रवर्तते। एकः गुणः मुख्यः भवति, अपरगुणद्वयं गौणं भवति। एवं मुख्यगौणभावेन भवति प्रवृत्तिः। किञ्च गुणाः कीदृशाः? अन्योन्य कीदृशाः गुणाः तावत् इति चेदुच्यते अन्योन्य आश्रयवृत्तयः। इदानीं गुणाः न हि कस्मिंश्चित् आश्रिताः, अतः एतेषां वस्तुतः आश्रयः वर्तते इति वक्तुं न शक्यते। अतः आश्रयत्वं नाम किमिति चेत् सहायकत्वं। सत्त्वं रजः तमः एकः गुणः अपरं गुणम् उपकरोति।
यथा सत्त्वगुणः रजोगुणं तमोगुणं च प्रकाशयति, रजोगुणः सत्त्वगुणं तमोगुणं च प्रवर्तयति, तमोगुणश्च सत्त्वगुणं रजोगुणं च नियमयति। अतः एकः गुणः अपरं गुणद्वयम् आश्रित्य अपरगुणद्वयं सहायकत्वेन स्वीकृत्य एव प्रवर्तते। ततः उच्यते गुणाः कीदृशाः? न अन्योन्यजननवृत्तयः। जननं नाम उत्पत्तिः। कथम् एकः गुणः अपरं गुणम् उत्पादयेत्? वयं जानीमहे एते गुणाः प्रकृतेः स्वरूपभूताः नित्याः इति। अतः एतेषाम् उत्पत्तिः न कथञ्चिदपि सङ्गच्छति। तर्हि कथं वक्तुं शक्यते अन्योन्यजननवृत्तयः इति? अत्र उच्यते यदा परिणामः, गुणानां परिणामः द्विधः भवति, सदृशपरिणामः विसदृशपरिणामश्च। यदा गुणत्रयवैषम्यकारणात् उत्पत्तिः भवति तदा विसदृशपरिणामः भवति। यदा च प्रलयः भवति, प्रतिसर्गः भवति, तदा विसदृशपरिणामः भवति, तदा सदृशपरिणामः भवति। एवम् अन्योन्यजननवृत्तयः इत्युक्ते यदा स्वरूपपरिणामः, अन्योन्यस्वरूपपरिणामे ते सहायकः भवति इति ज्ञातव्यं। न तु अत्र गुणाः उत्पद्यन्ते इति चिन्तनीयम्। किञ्च एते गुणाः कीदृशाः इति चेदुच्यते ते गुणाः अन्योन्यमिथुनवृत्तयः। अन्योन्यमिथुनवृत्तयः नाम एते सर्वदा सहभाविनः। सत्त्वं रजः तमः एते त्रयः गुणाः सर्वदा सहैव वर्तन्ते। एवं भवितुमर्हति एकः गुणः प्रधानः, अपरौ गुणौ च गुणीभूतौ अमुख्यौ तद्भवितुमर्हति, परन्तु सर्वदा एव गुणत्रयं समूहतया तिष्ठति। किञ्च सत्त्वगुणस्य किं तावत् स्वरूपमिति चेदुच्यते सत्त्वं लघु प्रकाशकं च। सत्त्वगुणः लघु भवति, गुरु न भवति। यथा वह्निः अग्निः लघुत्वकारणात् उपरि गच्छति, यथा वायुः लघुत्वकारणात् तिर्यक् गच्छति, एवं सत्त्वगुणः लघुः भवति, किञ्च प्रकाशकः भवति। अतः सत्त्वगुणात् यानि इन्द्रियाणि जायन्ते तेषां प्रकाशसामर्थ्यमस्ति। अतः सत्त्वगुणः भवति प्रकाशकः। रजोगुणः भवति उपष्टम्भकः चलश्च। उपष्टम्भकः नाम कः? अवसादं निरस्य प्रवर्तयति। एकं वस्तु अत्र तिष्ठति, अहं यदि तत् प्रवर्तयामि, अग्रे करोमि, तदा तस्मिन् प्रवृत्तिः आगच्छति। एवं रजोगुणः किं करोति? रजोगुणः प्रवर्तयति, सत्त्वगुणं रजोगुणं च प्रवर्तयति। रजोगुणः यदि न स्यात् तर्हि सत्त्वगुणस्य तमोगुणस्य च प्रवृत्तिरेव न सम्भवेत्। अतः रजोगुणः भवति प्रवर्तकः। किञ्च चलः, रजोगुणः भवति चलः, न स्थिरः, अयं चलः। तमोगुणस्य किं तावत् स्वरूपमिति चेदुच्यते गुरुवरणकं च। तमः भवति गुरु, वरणकं च। गुरु नाम एतत् स्थिरत्वं सम्पादयति, नियमनं करोति, किञ्च एतत् आवरयति, आवृणोति। अतः तमोगुणः किं करोति? नियमयति, आवृणोति च। यदि तमोगुणः न स्यात् तर्हि रजोगुणस्य सततं प्रवृत्तिः स्यात्, सदा एव उत्पत्तिः स्यात्, न तथा भवति। तमोगुणः तत्र नियमनं विदधाति। एवं सत्त्वं रजः तमः इति गुणत्रयं तेषां स्वरूपं च। इदानीं प्रश्नः भवति, एते गुणाः तर्हि परस्परविरोधिनः किल? सत्त्वगुणः भिन्नः, रजोगुणः भिन्नः, तमोगुणश्च भिन्नः। तर्हि पूर्वस्मिन् वर्गे भवता उक्तं यत् प्रकृतिः पुरुषस्य भोगार्थं मोक्षार्थं च प्रवर्तते, परन्तु प्रकृतेः स्वरूपभूताः एते ये गुणाः सन्ति, ते गुणाः यदि परस्परविरोधिनः, कथं ते सामूहिकतया, कथं ते एकीभूय कार्यं कर्तुं
सम्भवेयुः। यथा सुन्दः उपसुन्दः इति असुरद्वयं वयं जानीमः। दिव्यकन्यां दृष्ट्वा तस्याश्च लाभेच्छया सुन्दः उपसुन्दः युद्धं कृतवन्तौ, किञ्च असुरद्वयमेव एकमपरं मारितवान्। तर्हि अत्रापि किं तथा न सम्भवेत् उच्यते? न। अत्र उदाहरणं दीयते प्रदीपवच्च अर्थतो वृत्तिः। यथा प्रदीपे वर्तिः वर्तते, वर्तिः नाम यत्र अग्निः ज्वलति वर्तिः, तैलं वर्तते, किञ्च प्रदीपः वर्तते। इदानीं वर्तिः तैलं किञ्च वह्निः, वर्तिः तैलं किञ्च वह्निः प्रदीपे वर्तते। इदानीं वह्निः किं करोति? वर्तिं दहति, तैलं च दहति। किञ्च तर्हि एतेषां परस्परविरोधित्वम् अस्ति, परन्तु तथापि प्रकाशरूपं प्रदीपस्य यत् कार्यम् एतत्त्रयं मिलित्वा एव करोति। किञ्च अस्माकं शरीरधारणं धातुत्रयेण भवति। वातः, पित्तः, श्लेष्मा च एते च परस्परविरोधिनः, तथापि शरीरधारणरूपं कार्यम् एते विदधति। अतः एवं सत्त्वं रजः तमः परस्परविरोधिनः एते गुणाः, तथापि पुरुषस्य भोगं मोक्षं च एते सम्भूय साधयन्ति इति सांख्यकारिकाग्रन्थे सुन्दरं स्पष्टतया। इदानीं सांख्यदर्शनसम्बद्धाः केचन मुख्यविषयाः सन्ति, तान् विषयान् इदानीं वयम् आलोचयामः। सृष्टिः भवति, परन्तु तत्र प्रकृतेः सृष्टिः भवति, तत्र चेतनरूपेण पुरुषः, तत् प्रकृतिः पुरुषः इति तत्त्वद्वयं, तत्र पुरुषः चेतनः, प्रकृतिश्च जडा इति वयं ज्ञातवन्तः। पुरुषस्य अकर्तृत्वम्, इदानीं चैतन्यं कर्तृत्वम् एतद्वयं सम्भूय न तिष्ठति, एकत्र न तिष्ठति। कुतः? यतः पुरुषः चेतनः भवति, परन्तु सः अकर्ता भवति। कुतः अकर्ता भवति? यतः ज्ञान इच्छाकृतिः, कार्यानुकूल ज्ञान इच्छाकृतिमत्वं पुरुषे न सम्भवति इति पूर्वस्मिन् वर्गे अस्माभिः आलोचितम्। अतः पुरुषस्य न कर्तृत्वं, पुरुषः अकर्ता, बुद्धिश्च जडा, ज्ञातम्। एवं पुरुषे चेतनत्वं वर्तते, परन्तु अकर्तृत्वं वर्तते। बुद्धौ च जडत्वं वर्तते, किञ्च परिणामित्वं वर्तते। बुद्धिः परिणमते। एवं यदा सृष्टिः भवति तदा बुद्धौ पुरुषस्य प्रतिबिम्बं सम्भवति। तत् प्रतिबिम्बकारणात् प्रकृतौ कर्तृत्वं सम्भवति। न हि साक्षात् कर्तृत्वं प्रकृतौ, प्रकृतिकार्यभूतायां बुद्धौ वा अस्ति। तत् कर्तृत्वम् आरोपितं कर्तृत्वं, न स्वाभाविकम् इति अग्रे वयम् आलोचयामः। एवं पुरुषः भवति चेतनः अकर्ता, बुद्धिश्च भवति जडा परिणामिनी च। एवं प्रधानम् एव जगतः कर्त्री इति कथं वक्तुं शक्यते? प्रधानादेव जगत् उत्पद्यते इति कथं वक्तुं शक्यते? पूर्वस्मिन् वर्गे अस्माभिः उक्तं किल यत् प्रधानमेव जगतः कर्त्री भवति। उच्यते इदं यत् जगत् दृश्यते सर्वं सुख दुःख मोहात्मकं। कार्यरूपं यदिदं जगत् तत् सुख दुःख मोहात्मकं। यदेव जडं वस्तु वर्तते तत् सुखं दुःखं मोहं च जनयति। अतः एतेषां कार्यभूतानां वस्तूनां कारणं यद् भवेत् तदपि सुख दुःख मोहात्मकं भवेत्। यतः कार्यं कारणाद् न अत्यन्तं भिद्यते। किञ्च सांख्यदर्शने सत्कार्यवादः अङ्गीक्रियते, यश्च अस्माकम् अग्रिमवर्गस्य आलोचनविषयः। तत्र उच्यते यत् कारणे एव कार्यम् अनभिव्यक्ततया तिष्ठति। अतः कार्यकारणयोः अत्यन्तं भेदः नास्ति। तस्मात् कार्यं यदि सुखदुःखमोहात्मकं स्यात् तर्हि तस्य कारणमपि सुखदुःखमोहात्मकं भवेत् इति युक्त्या, इति हेतुत्वेन अङ्गीकृत्य वक्तुं शक्यते यत् अवश्यमेव सुखदुःखमोहात्मकं प्रधानम् अथवा सुखदुःखमोहात्मिका प्रकृतिः सुखदुःखमोहात्मकस्य अखिलस्य जगतः कारणरूपेण वर्तते। यथा
सुवर्णाद् अलङ्कारः निर्मीयते, सुवर्णालङ्कारः, तस्य सुवर्णालङ्कारः सुवर्णमयः भवति। इदानीं तस्य अलङ्कारस्य कारणरूपेण सुवर्णमेव वर्तते। एवं सुखदुःखमोहात्मकस्य अखिलस्य जगतः कारणरूपेण सुखदुःखमोहात्मकं प्रधानमेव वर्तेत। इदानीं प्रश्नः भवति यत् प्रकृतिः प्रवर्तते किल, प्रकृतिः जडा परन्तु प्रवर्तते, प्रवृत्तिः निष्प्रयोजना न भवति, तर्हि प्रकृतेः प्रवृत्तौ कस्तावत् हेतुः? प्रकृतिः प्रवर्तते किमर्थम्? अत्र उच्यते पुरुषस्य भोगापवर्गसिद्धये प्रकृतेः प्रवृत्तिः भवति। पुरुषस्य भोगः यथा सम्भवेत्, पुरुषस्य अपवर्गः मोक्षः यथा सम्भवेत्, तदर्थं प्रकृतेः प्रवृत्तिः भवति। इदानीं प्रश्नः भवति, प्रकृतिः जडा किल, तर्हि जडायाः प्रकृतेः प्रवृत्तिः कथं सम्भवति? उदाहरणरूपेण उच्यते यथा गवि दुग्धम् उत्पद्यते, यदा तस्य वत्सः भवति, इदानीं तस्य दुग्धस्य वत्सविवृद्ध्यर्थं, वत्सस्य यथा पुष्टिः स्यात् तदर्थं प्रवृत्तिः दृश्यते। एवं वत्सविवृद्ध्यर्थं यथा दुग्धस्य प्रवृत्तिः दृश्यते, एवं पुरुषस्य भोगार्थम् अपवर्गार्थं च दृश्यते प्रकृतेः जडस्यापि प्रवृत्तिः इति सांख्याचार्याः स्थिरीकुर्वन्ति। एवं सांख्ये सांख्यदर्शने ईश्वरस्य किं तावत् स्थानम् इति चेत् सांख्यदर्शने ईश्वरस्य अङ्गीकारः नास्ति, सांख्यदर्शने ईश्वरः नाङ्गीकृतः। परन्तु सांख्यदर्शनम् अङ्गीकृत्यापि विद्यते यद् योगदर्शनं, तस्मिन् योगदर्शने ईश्वरः अङ्गीकृतः वर्तते, परन्तु सः ईश्वरः जगत्कर्ता नास्ति, जगतः कर्तृरूपेण प्रकृतिरेव अङ्गीक्रियते। तत्र ईश्वरः कः तत्र इति चेत्, ईश्वरः तत्र अस्मादृशः एव कश्चित् पुरुषः, परन्तु तत्र विशेषः कश्चित् वर्तते। यतं तत्र क्लेश कर्म विपाक आशय एतदखिलरहितः भवति सः ईश्वरः, एतावदेव। परन्तु सः पुरुषविशेषः, न हि तस्य जगत्कर्तृत्वमपि अङ्गीक्रियते। एवं सांख्ये ईश्वरस्य अङ्गीकारः न भवति। योगदर्शने ईश्वरः अङ्गीक्रियते, परन्तु तत्र न हि जगत्कर्तृरूपेण, परन्तु पुरुषविशेषरूपेण कश्चित् विशेषः पुरुषः, एतावन्मात्रमेव तस्य स्वीकारः। इदानीं सांख्यदर्शने यद् बहु रुचिकरः विषयः भवति सृष्टिविचारः, तस्मिन् विषये इदानीम् आलोचना प्रवर्तते। सांख्यदर्शने सृष्टिः कथं भवति, सृष्टिः किमर्थं भवति इति अस्माभिः ज्ञातं। यत् पुरुषस्य भोगापवर्गार्थं सृष्टिः भवति, अस्माभिः ज्ञातं सृष्टिः कस्मात् भवति, प्रकृतेः भवति। तत्र च कारणरूपेण किं वर्तते, पुरुषसान्निध्यं वर्तते। तर्हि एवं वक्तुं शक्यते, पुरुषस्य सान्निध्यवशात् प्रकृतौ गुणवैषम्यं जायते। गुणत्रयसाम्यावस्था प्रकृतिः, यदा सा साम्यावस्था पुरुषसन्निधानकारणात् नश्यति तदा वैषम्यं भवति। एवं यदा प्रकृतौ वैषम्यं भवति तदा सृष्टिः। एवं तत्र सृष्टौ च कारणं किं, कस्मात् सृष्टिः इति चेदुच्यते त्रिगुणतः समुदयात् च। त्रिगुणतः नाम प्रलयावस्थायां गुणानां सदृशपरिणामः भवति, किञ्च सृष्टि अवस्थायां वैषम्य अवस्थायां विसदृशः परिणामः भवति। एवं गुणाः परस्परं मिलित्वा सम्भूय सृष्टिकार्यं सम्पादयन्ति, किञ्च गुणाः प्रलयकाले तेषां पुनः स्वस्वरूपं प्रति तेषाम् आगमनं भवति, सदृशपरिणामः इति भवति, न विसदृशपरिणामः भवति। इदानीं गुणाः त्रयः एव, एभिः त्रिभिः गुणैः कथं विचित्रं जगत् उत्पद्यते इति सुतरां प्रश्नः। तदा एकम् उदाहरणं दीयते। मेघात् सलिलम् एकविधमेव पतति, परन्तु तत् सलिलं यदा नारिकेलमध्ये गच्छति तदा तत् मधुरं भवति, यदा तदेव आम्रमध्ये गच्छति कदाचित् अम्लं भवति।
एकमेव सलिलं यदा विविध विविध आश्रय कारणात् आश्रय भेदात् भिन्नं भिन्नं भवति तथैव सृष्टिस्थलेपि गुणानां परस्पर आश्रय कारणात् तथा वैविध्यम् आगच्छति। उदाहरणरूपेण स्वीकुर्वन्तु, यथा सर्वे वर्णाः रक्तवर्ण, हरिद्वर्ण, किञ्च कृष्णवर्ण, RGB रेड ग्रीन ब्लैक इति वर्णत्रयादेव सर्वेषां वर्णानाम् आविर्भावः। कुत्रचित् एकः वर्णः अधिकः वर्तते, अपरवर्णद्वयम् अल्पमल्पम् अस्ति, तदा एकविधः वर्णः भवति। यदा एवं प्रकारेण विविधाः वर्णाः सृज्यन्ते, एवं प्रकारेण गुणत्रयस्थलेपि बोद्धव्यम्। एकः गुणः मुख्यः भवति, अपरगुणद्वयं यदि विविध मात्रायां भवति, अपरगुणद्वयं गुणीभावम् आश्रित्य वर्तते, तदा भिन्ना भिन्ना सृष्टिः भवति। अतः उच्यते प्रतिगुणाश्रय विशेषात्। एकमेकं गुणम् आश्रित्य विशेषः उत्पद्यते, तस्मात् किं भवति, तस्मात् विचित्रं जगत् उत्पद्यते। इदानीं प्रश्नः भवति, पूर्वम् अस्माभिः केवलम् उद्दिष्टं नामतः उल्लिखितं यत् प्रधानपुरुषसंयोगः इति। इदानीं प्रकृतिः एव सृष्टौ कारणं, परन्तु प्रकृतिः जडा, तर्हि स स्वतः न प्रवर्तते। इदानीं कर्तृत्वं नाम ज्ञान इच्छा कृतिमत्वं। प्रकृतौ कृतिः संभवति, परन्तु ज्ञानम् इच्छा च न संभवति। इदानीं पुरुषे ज्ञानम् इच्छा संभवति, परन्तु कृतिः न संभवति। कुतः? पुरुषः अकर्ता, क्रियारहितः, तस्मात्। अतः कथं सृष्टिः भवेत् इति चेदुच्यते, बहु रुचिकरत्वेन उच्यते यत् प्रधानपुरुषसंयोगात्। इदानीं कीदृशः अयं संयोगः? यथा हस्तपुस्तकसंयोगः तथा संयोगः वा? अथवा मेषद्वयं यदा युद्धं करोति तयोः यथा परस्पर प्राप्तिरूपः संयोगः तथा वा इति चेत् न। पुरुषः असङ्गः भवति, तस्य केनचित् सम्बन्धः एव न सम्भवति। तर्हि कथं संयोगः इति चेदुच्यते यथा सूर्यः आकाशे वर्तते, अधः घटः वर्तते, घटे जलं वर्तते। इदानीं घटे यद् जलं वर्तते तस्मिन् जले सूर्यस्य प्रतिबिम्बं दृश्यते। इदानीं सूर्यः घटगतजलेन सह न साक्षात् संयुक्तः, तथापि तयोः सन्निधानवशात् संयोगः सम्भवति। अयं न वस्तुतः संयोगः, सन्निधानमेव। एवं यदा बुद्धौ पुरुषस्य प्रतिबिम्बं, बुद्धिः स्वच्छा भवति, यथा स्फटिकः स्वच्छः भवति, एवं बुद्धिः स्वच्छा भवति। बुद्धिः प्रतिबिम्बं ग्रहीतुं शक्नोति। एवं यदा बुद्धौ पुरुषस्य प्रतिबिम्बं भवति, तदा अचेतना अपि बुद्धिः चेतनवत् भवति। बुद्धिः अचेतना, जड़ा, परन्तु पुरुषस्य प्रतिबिम्बकारणात् तत्र चैतन्यं भवति। तदा पुरुषे चैतन्य प्रतिबिम्बकारणात् ज्ञानमस्ति। पुरुषे तत्र बुद्धौ इच्छा अपि संभवति, किञ्च बुद्धौ तदा कृतिः, व्यापारः अपि संभवति। अतः उच्यते तस्मात् तत्संयोगात् नाम पुरुषसंयोगात् अचेतनं चेतनावत् इव। किम् अचेतनम्? अचेतनं लिंगं चेतनावत् इव। एवं लिंगं नाम लिंगशरीरं, तच्च 18 अवयव विशिष्टम् इति सांख्ये अङ्गीक्रियते। तद् यद् लिंगशरीरम् 18 अवयव विशिष्टं तद् अचेतनमपि पुरुषसंयोगात् चेतनम् इव भवति। इदमेव लिंगशरीरं देहात् देहान्तरं गच्छति। इदानीं लिंगशरीरे 18 अवयवा के इति चेत् बुद्धिः, अहङ्कारः, मनः, 5 ज्ञानेन्द्रियाणि, 5 कर्मेन्द्रियाणि, 5 तन्मात्राणि च। एवं वेदान्तदर्शने 5 वायवः अङ्गीक्रियन्ते, परन्तु अत्र सांख्यदर्शने 5 वायवः नाङ्गीक्रियन्ते। लिङ्गशरीर अंशभूततया अत्र 5 तन्मात्राणां ग्रहणं भवति। एवम् अचेतनं यद् लिङ्गशरीरं तदपि चेतनावत् भवति। कुतः? पुरुषसंयोगात्।
तस्मादेव प्रकृतौ कर्तृत्वं सिद्ध्यति, अतः प्रकृतिः जगत्कर्त्री इति उच्यते। इदानीं सृष्टेः किं प्रयोजनम् इति चेत् प्रधानस्य दर्शनार्थं पुरुषस्य कैवल्यार्थं च। एतत् कीदृशम्? इदानीं प्रधानं नाम प्रकृतिः, प्रकृतेः अपरं नाम भवति प्रधानम्। इदानीं प्रधानं प्रकृतिः वा जडा अस्ति, सा प्रकृतिः स्वात्मानं भोक्तुं न शक्नोति, किञ्च प्रकृतिः स्वात्मानं द्रष्टुं न शक्नोति, अतः कश्चित् द्रष्टा कश्चित् भोक्ता च आवश्यकः। इदानीं तस्य प्रधानस्य यथा दर्शनं भोगः सम्भवेत्, तदर्थं प्रधानात् विचित्र सृष्टिः प्रारभते, पुरुषश्च प्रकृतेः कार्याणि च भुङ्क्ते, पुरुषस्य भोगः सम्भवति। एतत् प्रकृतेः दृष्ट्या। पुरुषस्य कैवल्यार्थं च सृष्टिः अपेक्षिता, अतः प्रधानस्य दर्शनार्थं पुरुषस्य च कैवल्यार्थं सृष्टिः अपेक्षिता। तर्हि सृष्टिः अत्र कथं सम्भवेत्? यतः प्रकृतिः अचेतना, पुरुषश्च चेतनः। प्रकृतौ क्रिया सम्भवति, पुरुषे क्रिया न सम्भवति। अत्र उच्यते पङ्गुन्धवत् सृष्टिः प्रवर्तते इति। एका कथा अस्ति। इदानीम् एकः पङ्गुः, पङ्गुः कः? यः चलितुं न शक्नोति, चलच्छक्तिहीनः भवति पङ्गुः। अन्धः कः? यः द्रष्टुं न शक्नोति। इदानीम् एकः पङ्गुः, एकः अन्धश्च एकस्मिन् वने तस्य मित्रैः, ते नाम तयोः मित्रैः त्यक्तौ। इदानीं पङ्गुः चलितुं न शक्नोति, अतः सः स्वस्य गन्तव्यं प्राप्तुं कदापि न शक्नोति। अन्धः द्रष्टुं न शक्नोति, अतः सः न जानाति मार्गनिर्देशः कथं भवेत् इति। इदानीं यदि अन्धस्य स्कन्धे पङ्गुः आरोहति, पङ्गुः मार्गनिर्देशं करोति, अन्धः तदनुसारं चलति, तर्हि किं भवति? उभयोरेव गन्तव्यप्राप्तिः भवति। एवं पुरुषः चेतनः परन्तु अकर्ता, प्रकृतिः अचेतना परन्तु तत्र व्यापारः सम्भवति। इदानीं यदा प्रकृतौ बुद्धौ, प्रकृतिकार्ये बुद्धौ पुरुषस्य प्रतिबिम्बं भवति, तदा सृष्टिः सम्भवति, तदा प्रकृतौ कर्तृत्वं सम्भवति। एवं यथा पङ्गुन्धवत् भवति, पङ्गुन्धवत् लक्ष्यप्राप्तिः भवति, तथैव इहापि प्रधानपुरुषसंयोगवशात् सृष्टिः प्रवर्तते इति बोद्धव्यम्। एवं पङ्गुन्धवत् सृष्टिः भवति। इदानीं यदा गन्तव्यप्राप्तिः भवति, तदा पङ्गुः अन्धश्च युगपत् न तिष्ठतः। एवमेव यदा पुरुषस्य कैवल्यं सम्भवति, तदा पुनः प्रकृत्या सह संयोगः नापेक्षितः, तदा प्रकृत्या सह तस्य संयोगः नश्यति। वयं जानीमः प्रकृतिपुरुषविवेकज्ञानात् मोक्षः भवति। यदा विवेकज्ञानं भवति, तदा पुनः उभयोः अभेदः न सम्भवति। इदानीं सांख्यदर्शने सृष्टिक्रमः कः, कथं सृष्टिः प्रवर्तते इति इदानीं अस्माभिः द्रष्टुं शक्यते। आदौ एतत् पश्यन्तु भवन्तः, भवत्यश्च। आदौ प्रकृतिः अस्ति, प्रकृतेः महत्तत्त्वम् उत्पद्यते। अस्यैव महत्तत्त्वस्य बुद्धितत्त्वम् इति नाम। महत्तत्त्वात् अहङ्कारस्य आविर्भावः भवति। अहङ्कारात् पञ्चतन्मात्राणि किञ्च 11 इन्द्रियाणि आविर्भवन्ति। पञ्चतन्मात्रेभ्यः पञ्चमहाभूतानाम् आविर्भावः। अतः इयं या प्रकृतिः सा मूलप्रकृतिः इति उच्यते। प्रथमवर्गे स्वामिपादैः भवद्भिः पाठितमेतत्। महत्तत्त्वम् अहङ्कारः पञ्चतन्मात्राणि, एतानि अष्टौ प्रकृतयः इति उच्यन्ते, किञ्च प्रकृतिविकृतयः इत्यपि उच्यन्ते। प्रकृतिः कथं? यतः एतस्मात् कस्यचित् वस्तुनः उत्पत्तिः भवति। यथा महत्तत्त्वात् अहङ्कारस्य उत्पत्तिः, यथा पञ्चतन्मात्रेभ्यः पञ्चमहाभूतानाम् उत्पत्तिः, किञ्च एते विकारभूताः अपि। कुतः?
यतः कस्माच्चित् कारणात् उत्पद्यते। इदं महत्तत्त्वम्। अयं प्रकृतिः अपि विकृतिः अपि। कुतः प्रकृतिः? यतः प्रकृतेः प्रधानात् उत्पद्यते, तस्मात् प्रकृतिः। तस्मात् अयं विकृतिः। अहङ्कारः महत्तत्त्वात् उत्पद्यते, अतः अहङ्कारस्य कारणं प्रकृतिः भवति महत्तत्त्वम्। अतः महत्तत्त्वं प्रकृतेः विकृतिः भवति, अहङ्कारस्य प्रकृतिः भवति। एवं पञ्चतन्मात्राणि अहङ्कारस्य विकृतिः भवति, पञ्चमहाभूतानां प्रकृतिः भवति। एवम् अन्यत्रापि बोद्धव्यम्। अत्र पञ्चमहाभूतानि किञ्च एकादश इन्द्रियाणि एताः विकृतयः भवन्ति। यतः एतस्मात् कस्यचित् वस्तुनः पुनः उत्पत्तिः न भवति। इदानीं पञ्चतन्मात्राणि कानि? पञ्चमहाभूतानां सूक्ष्मावस्था भवति पञ्चतन्मात्राणि। इदानीं पञ्चतन्मात्राणि कानि? शब्दः, स्पर्शः, रूपं, रसः, गन्धः इति पञ्चतन्मात्राणि। पञ्चमहाभूतानि कानि? शब्दात् जायमानः आकाशः, स्पर्शात् जायमानः वायुः, रूपात् जायमानः तेजः, रसात् जायमानं जलं, गन्धात् जायमाना पृथिवी। एवं पञ्चमहाभूतानि भवन्ति। एकादश इन्द्रियाणि कानि इति चेत् पञ्चज्ञानेन्द्रियाणि। चक्षुः, कर्णः, नासिका, जिह्वा, त्वक्, पञ्चज्ञानेन्द्रियाणि वर्तन्ते। वाक्, पाणिः, पादः, पायुः, उपस्थः। किञ्च उभयात्मकं नाम ज्ञानेन्द्रियमपि भवति, कर्मेन्द्रियमपि भवति। किं तत्? मनः। एवं पञ्चज्ञानेन्द्रियाणि, पञ्चकर्मेन्द्रियाणि, मनः इति सम्भूय इदानीं उत्पन्नानां वस्तूनां स्वरूपं किञ्चित् आलोच्यते। आदौ प्रकृतेः महत्तत्त्वम् उत्पद्यते इति अस्माभिः उक्तम्। इदानीम् इदं यद् महत्तत्त्वं, तस्य किं तावत् स्वरूपं, बुद्धितत्त्वस्य अस्य किं तावत् स्वरूपम् इति चेदुच्यते अध्यवसायः बुद्धेः धर्मः भवति। अध्यवसायः बुद्धेः धर्मः। इदानीं अध्यवसायः नाम निश्चयः। तच्च कथं भवति? आदौ कस्मिंश्चित् विषये ज्ञानम् उत्पद्यते। घटः। इदानीं तत्र अभिमानः, तदुत्तरम् अभिमानः भवति यत् अहं घटनिर्माणे समर्थः, अहमत्र अधिकारी, एवं अभिमानम् उत्पद्यते। ततः मया घटः निर्मेयः इति अध्यवसायः इति निश्चयः भवति। एवं निश्चयात्मिका भवति, निश्चयरूपवृत्तिविशिष्टा भवति बुद्धिः। अतः उच्यते अध्यवसायः बुद्धेः धर्मः। एतद् अन्यथापि वक्तुं शक्यते। इदानीं चिन्तयन्तु, पुरतः किञ्चित् वर्तते, सः स्थाणुः नाम मृतवृक्षः उत पुरुषः इति वक्तुं न शक्यते, संशयः अस्ति। यदा वयं कथयामः अरे अयं पुरुषः, कुतः अयं भाषते, तस्माद् अयं पुरुषः, अन्धकारे यद्यपि स्पष्टतया द्रष्टुं न शक्यते, तथापि यतः भाषते, वृक्षः भाषितुं न समर्थः, अयं यतः भाषते अयं पुरुषः इति निश्चयः भवति। तर्हि निश्चयः नाम संशयरहितः कश्चन प्रत्ययः, काचन वृत्तिः। एवम् अध्यवसायः भवति बुद्धेः धर्मः, बुद्धिः अध्यवसायः। किञ्च बुद्धौ चत्वारः सात्विकधर्माः वर्तन्ते, किञ्च चत्वारः तामसधर्माः वर्तन्ते। के ते चत्वारः सात्विकधर्माः इति चेत् धर्मः, ज्ञानं, विराग, ऐश्वर्यम् इति चत्वारः सात्विकधर्माः बुद्धौ भवन्ति। किञ्च अधर्मः, अज्ञानम्, अभिरागः, अनैश्वर्यम् इति चत्वारः तामसधर्माः अपि बुद्धौ वर्तन्ते। इदानीं ये सात्विकधर्माः भवन्ति ते मोक्षं प्रति नयन्ति, ये च तामसधर्माः ते संस्कृतिं प्रति, संसारं प्रति, जनन मरण चक्रं प्रति नयन्ति। इदानीम् अयं प्रश्नः भवितुमर्हति, यत् निश्चयः क्रियते किल अयं पुरुषः इति, अथवा मया घटः निर्मेयः इति, अयं निश्चयः बुद्धिः कथं कर्तुं शक्नोति? बुद्धिः जडः कथं निश्चयं कर्तुं शक्नोति?
अत्र समानमेव उत्तरं भवति यत् पुरुषसन्निधानादेव बुद्धेः निश्चयः सम्भवति। यथा एकः स्फटिकः वर्तते, स्फटिकस्य वर्णः कीदृशः भवति? श्वेतः भवति। इदानीं तस्य पार्श्वे यदि रक्तवर्णं जपाकुसुमं यदि स्थाप्यते तदा स्फटिकस्य वर्णः कीदृशः भवति? रक्तवर्णः भवति। इदानीं स्फटिकस्य कः वर्णः? श्वेतः, परन्तु रक्तवर्णः भाति कस्मात्? जपाकुसुमसान्निध्यकारणात्। एवमेव बुद्धिः जडा, तस्य निश्चयः न सम्भवति। परन्तु यदा पुरुषः सन्निधौ तिष्ठति, यदा पुरुषसन्निधानं भवति तदा बुद्धिः अपि चेतनवत् प्रवर्तते। ज्ञातम्? अतः बुद्धिः जडा अपि पुरुषसन्निधानात् निश्चयरूपं यत् चेतनकृत्यं तत् कर्तुं शक्नोति। इतः परम् अहङ्कारविषये उच्यते। अहङ्कारः नाम कः? बुद्धितत्त्वात् अहङ्कारस्य उत्पत्तिः भवति। इदानीं कीदृशः अयम् अहङ्कारः इति चेत् अभिमानात्मकः भवति अहङ्कारः। अहम् अहम् इति ईगो यदुच्यते आङ्ग्लभाषायां, तस्य सामीप्यं भजते। अहङ्कारः कीदृशः? एकस्मिन् विषये अस्माकम् अभिमानः भवति यत् एतत् मद् अतिरिक्तः कोऽपि कर्तुं न समर्थः, अहमेव एतत् कर्तुं समर्थः इति या अहमहमिकया प्रवृत्तिः, सा प्रवृत्तिः अहङ्कारः भवति। तर्हि अहङ्कारः कः? अभिमानात्मकः। अहम् अहम् इति अभिमानात्मकः भवति अहङ्कारः। अस्माद् इदानीम् अहङ्कारोऽपि गुणत्रयात्मकः, सर्वमेव गुणत्रयात्मकं। यतः गुणत्रयात्मिकायाः प्रकृतेः एव एतेषाम् उत्पत्तिः भवति, अतः कार्यभूतानाम् एतेषामपि गुणत्रयात्मकत्वम्। एवं यदा सत्त्वगुणस्य आधिक्यं भवति अहङ्कारे, सः अहङ्कारः वैकृतः अहङ्कारः इति उच्यते। तस्माद् वैकृत अहङ्कारात् 11 इन्द्रियाणि समुत्पद्यन्ते। तत्रापि द्रष्टव्यं, यदा सात्विके अपि अहङ्कारे सत्त्वगुणः उत्कटः वर्तते तदा तस्माद् अहङ्कारात् मनसः समुत्पत्तिः। यदा च सत्त्वगुणः मध्यमतया वर्तते तदा ज्ञानेन्द्रियाणाम् उत्पत्तिः। यदा च निकृष्टसत्त्वगुणः वर्तते, नाम रजस्तमोभिभूतः, सत्त्वगुणः अधिकतया वर्तते परन्तु रजोगुणस्य तमोगुणस्यापि किञ्चिदाधिक्यं वर्तते। एवं यदा भवति तदा कर्मेन्द्रियाणां समुत्पत्तिः भवति। एवं वैकृताद् अहङ्कारात् 11 इन्द्रियाणाम् आविर्भावः। तमः प्रधानात् अहङ्कार यदा च अहङ्कारे तमसः किञ्चित् प्राधान्यं जायते तदा 5 तन्मात्राणि उत्पद्यन्ते। यतः 5 तन्मात्राणि तमः कार्याणि, तत्र तमोगुणस्य एव आधिक्यं दृश्यते, जडत्वं दृश्यते, नाम जाड्याधिक्यं दृश्यते। तस्मात् तत् तमः प्रधानं। तच्च कुतः उत्पद्यते इति चेत् तमः प्रधानात् अहङ्कारात् उत्पद्यते। तैजसाद् अहङ्कारात् तु उभयोः समुत्पत्तिः। कुतः? यतः यदि रजोगुणः, तैजसः अहङ्कारः नाम रजोगुणविशिष्टः अहङ्कारः। इदानीं रजोगुणः यदि न स्यात् तर्हि सत्त्वगुणस्य तमोगुणस्य च प्रवृत्तिरेव न स्यात्। अतः रजोगुणविशिष्टः यः अहङ्कारः, यः तैजसः अहङ्कारः, तस्मात् तैजसाद् अहङ्कारात् उभयोः अपि उत्पत्तिः भवति इति उच्यते। अतः तैजसाद् उभयम् इति साङ्ख्यकारिकायाम् अस्ति। इदानीम् इन्द्रियाणां विषये किञ्चित् आलोचयामः, तन्मात्राणां विषये च किञ्चित्। 5 ज्ञानेन्द्रियाणि सन्ति: श्रोत्रं, त्वक्, नेत्रं, रसना, नासिका च। इदानीं श्रोत्रेन्द्रियं किं करोति? श्रोत्रेन्द्रियं पश्यति, दर्शनं तस्य कार्यं। त्वगिन्द्रियं किं करोति? स्पर्शः तस्य कार्यं। नेत्रस्य श्रोत्रस्य किं कार्यं? श्रोत्रस्य किं कार्यं? श्रोत्रस्य कार्यं तावत् श्रवणं। श्रोत्रं किं करोति? शृणोति। त्वगिन्द्रियस्य किं कार्यं? त्वगिन्द्रियस्य कार्यं भवति स्पर्शः। नेत्रस्य किं कार्यं? नेत्रस्य कार्यं भवति दृष्टिः, दर्शनं।
रसनेन्द्रियस्य किं कार्यमिति चेत् रसनेन्द्रियस्य रसग्रहणं कार्यं, घ्राणेन्द्रियस्य नासिकायाः किं कार्यमिति चेत् नासिकायाः कार्यं भवति घ्राणं, घ्राणग्रहणम्। एवं पञ्च ज्ञानेन्द्रियाणि सन्ति, तथैव पञ्च कर्मेन्द्रियाणि अपि सन्ति। वाक्, पाणिः, पादः, पायुः उपस्थश्चेति। वागिन्द्रियं किं करोति? वागिन्द्रियं वचने, कथने सहायतां करोति। पाणिः किं करोति? पाणिः नाम हस्तः, पाणिः आदाने सहायतां करोति। पादौ किं कुरुतः? पादौ गमने सहायतां कुरुतः। पायुः किं करोति? पायुः विसर्जने, मलत्यागे सहायतां करोति। उपस्थः किं करोति? उपस्थः नाम जननेन्द्रियं, तदपि कर्मेन्द्रियं वर्तते। जननेन्द्रियं किं करोति? आनन्दलाभे सहायतां करोति। एवं पञ्च ज्ञानेन्द्रियाणां पञ्च कर्मेन्द्रियाणां च कार्यमस्ति भिन्नं भिन्नं। मनस्तु ज्ञानेन्द्रियमपि भवति, कर्मेन्द्रियमपि भवति। एवं पञ्च तन्मात्राणि सन्ति अस्माभिः तत् तालिकायां चित्रे प्रदर्शितं। शब्दः, स्पर्शः, रूपं, रसः, गन्धः च। एतानि पञ्च तन्मात्राणि पञ्च महाभूतानां सूक्ष्म स्वरूपम् इति वक्तुं शक्यते। ज्ञातम्? एवं पञ्च तन्मात्राणि पञ्च महाभूतानां सूक्ष्मं स्वरूपं भवति। एतेभ्यः पञ्च तन्मात्रेभ्यः पञ्च महाभूतानाम् आविर्भावः भवति। पंचमहाभूतानि कानि? आकाशः, वायुः, अग्निः, जलं, पृथिवी च। शब्दतन्मात्रात् आकाशस्य समुत्पत्तिः भवति, स्पर्शतन्मात्रात् वायोः समुत्पत्तिः भवति, रूपतन्मात्रात् अग्नेः समुत्पत्तिः भवति, रसतन्मात्रात् जलस्य आविर्भावः भवति, गन्धतन्मात्रात् च पृथिव्याः आविर्भावः भवति। इदानीं चित्रे अस्माभिः दृष्टं यत् अष्टौ प्रकृतयः सन्ति। प्रकृतिविकृतिरूपेणापि एतेषां ग्रहणं भवति। कास्ताः अष्टप्रकृतयः इति चेत् पञ्च तन्मात्राणि, अहङ्कारः, बुद्धिः, किञ्च प्रकृतिः। एवम् अष्टौ, तत्र पञ्च तन्मात्राणि किञ्च एतत्त्रयं मिलित्वा अष्टौ प्रकृतयः। एतानि कारणभूतानि भवन्ति। एतेभ्यः किञ्चित् कार्यम् उत्पद्यते। यतः पञ्च तन्मात्रेभ्यः पञ्च महाभूतानाम् आविर्भावः, अहङ्कारात् एकादश इन्द्रियाणां पञ्च तन्मात्राणां च आविर्भावः, बुद्धेः अहङ्कारस्य आविर्भावः, प्रकृतेश्च बुद्धेः आविर्भावः। एतानि सर्वाणि करणानि, इन्द्रियाणि कति इति चेत् 13 करणानि भवन्ति। बुद्धिः, अहङ्कारः, मनः, किञ्च पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि सम्भूय मिलित्वा 13 करणानि भवन्ति। एतेषु बाह्य विषय ग्रहण असमर्थानि भवन्ति त्रीणि: मनः, बुद्धिः, अहङ्कारश्च। एतानि मनोबुद्ध्यहङ्काराणि, एते मनोबुद्ध्यहङ्काराः तत् पञ्च ज्ञानेन्द्रिय सहायताम् अङ्गीकृत्य एव बाह्यं वस्तु ज्ञातुं शक्नुवन्ति। तस्मात् एतत् अन्तःकरणम्, अन्तः तिष्ठति एतानि करणानि। बाह्य विषय ग्रहणे असमर्थानि एतानि। ज्ञातम्? एवम् अन्तःकरणं भवति त्रिविधम्। एतेषां त्रयाणाम् अन्तःकरणानां व्यापारः भूताः भवन्ति पञ्चवायवः। व्यापारभूताः इति भवन्ति। पञ्चवायवः के इति चेत् प्राणः, अपानः, व्यानः, उदानः, समानश्च इति पञ्चवायवः। वस्तुतस्तु एकः एव वायुः वर्तते, तस्य स्थानभेदात् भिन्नेषु भिन्नेषु स्थानेषु एतेषां स्थितिः यदा भवति तदा भिन्नं भिन्नं नाम। एकः एव वायुः हृदये यदा वर्तते तदा सः वायुः प्राणः इति उच्यते। यदा मलद्वारे वर्तते पायुदेशे तदा तस्य एव वायोः नाम भवति अपानः। यदा कण्ठदेशे वर्तते तदा तस्य वायोः नाम भवति उदानः। यदा नाभिदेशे वर्तते तदा तस्य वायोः नाम भवति समानः। त्वग्वर्ती सर्वदेहे वर्तते यः वायुः सः वायुः भवति व्यानः। अतः उच्यते हृदि प्राणः, गुदे अपानः,
समानो नाभिसंस्थितः उदानः कंठदेशस्थो ज्ञानः सर्वशरीरतः। एवं सृष्टिप्रक्रिया विषये अस्माभिः ज्ञातं। तर्हि पुनः एकवारं कथं सृष्टिः भवति इति चित्रं वयं पश्यामः। चित्रं पश्यामश्चेत् पुनः एतत् अस्माकं मनसि दृढतया गमिष्यति। तर्हि एतत् चित्रं भवन्तः भवत्यश्च मनसि स्थापयन्तु यत् प्रकृतेः महत्तत्त्वम् उत्पद्यते, महत्तत्त्वात् अहङ्कारः उत्पद्यते, अहङ्कारात् पञ्चतन्मात्राणि किञ्च एकादश इन्द्रियाणि, पञ्चतन्मात्रेभ्यश्च पञ्चमहाभूतानि उत्पद्यन्ते। इदानीम् इतः परं अस्माभिः व्यक्ताव्यक्तयोः साधर्म्यं वैधर्म्यं च अस्मिन् विषये आलोचयिष्यते। किं तावद् व्यक्तं किं वा अव्यक्तम् इति चेत् प्रकृतिः भवति अव्यक्ता। प्रकृतेः यद्यदुत्पद्यते तत् सर्वं भवति व्यक्तं। तर्हि प्रकृतिनामकं तत्त्वं भवति अव्यक्तं, प्रकृतेः यद्यदेव उत्पद्यते तत् सर्वं भवति व्यक्तम्। इदानीं व्यक्तानाम् अव्यक्तस्य च किञ्चित् साधर्म्यमस्ति, किञ्चित् वैधर्म्यमपि अस्ति। इदानीम् अहं मम मित्रम् उभौ यदि वर्तेते तर्हि सोऽपि मनुष्यः अहमपि मनुष्यः, तर्हि उभयोः साधर्म्यमस्ति। परन्तु मम नाम विवेकः, तस्य नाम सुरेशः, सः उन्नतः भवति, अहं तथा उन्नतः नास्मि। सः बहु बुद्धिमान् भवति, अहं तथा बुद्धिमान् नास्मि इति चेत् सः बहु सुन्दरः अस्ति, सः उपनेत्रं न धरति, अहम् उपनेत्रं धरामि, तर्हि एवं वैधर्म्यमपि वर्तते। एवं व्यक्तानाम् अव्यक्तस्य च साधर्म्यमपि अस्ति, वैधर्म्यमपि अस्ति। तद्विषये इदानीम् आलोचना प्रवर्तते। इदानीं व्यक्ताव्यक्तयोः किं तावद् वैधर्म्यम्, अस्मिन् विषये अस्माभिः आदौ आलोचितं सामान्यतः पूर्वस्मिन् वर्गे। इदानीं पुनः तद् आलोचयामः। यद् व्यक्तं भवति, व्यक्तं नाम कार्यभूतानि, प्रकृतेः कार्यभूतानि यानि अनित्यानि तत्त्वानि, तेषां केचन धर्माः वर्तन्ते। तत्र हेतुमत्वं यद् व्यक्तं भवति तत् हेतुमत् भवति। हेतुमत् नाम कश्चित् हेतुः तत्र वर्तते, कारणं वर्तते। इदानीं बुद्धितत्त्वं व्यक्तं भवति, अहङ्कारः व्यक्तः भवति। कुतः? यतः तत् हेतुमत् भवति। यतः बुद्धितत्त्वस्य हेतुरूपेण प्रकृतिः भवति, अहङ्कारतत्त्वस्य हेतुरूपेण बुद्धितत्त्वं भवति। इदानीम् एकादश इन्द्रियाणां किञ्च पञ्चतन्मात्राणां हेतुरूपेण अहङ्कारः तिष्ठति, पञ्चमहाभूतानां हेतुरूपेण पञ्चतन्मात्राणि तिष्ठन्ति। अतः व्यक्तानि सर्वाणि हेतुमत्, परन्तु प्रकृतिः अहेतुमत्। मूले मूलाभावाद् अमूलं मूलम् इति उच्यते। प्रकृतेः किमपि कार्यं नास्ति, तथा चेत् अनवस्था स्यात्। प्रकृतेः किमपि कार्यं तस्यापि किमपि कार्यम् इति चेत् व्यवस्था काचित् स्थितिः एव न सम्भवेत्। किञ्च एतानि कार्यभूतानि यानि व्यक्तानि तानि अनित्यानि भवन्ति, यतः उत्पद्यन्ते तस्मात् विनश्यन्ति। अव्यक्तं यद् भवति तत् नित्यं भवति, तत् न अनित्यं भवति। किञ्च यत् कार्यं भवति व्यक्तं तद् अव्यापि। कुतः? कार्यं न किमपि व्याप्य तिष्ठति, कारणं हि कार्यं व्याप्य तिष्ठति। यथा उदाहरणं, मृत्तिका घटं व्याप्य तिष्ठति। घटे मृत्तिका अस्ति, मृत्तिका कारणम्, अतः कारणं कार्यं व्याप्य तिष्ठति। अतः अव्यक्तं प्रकृतिः अखिलं व्यक्तं व्याप्य तिष्ठति, अतः अव्यक्तं व्यापी भवति। कार्यजातं व्यक्तं व्यापी न भवति, अव्यापी भवति। इदानीं व्यक्तं यद् भवति तत् सक्रियं भवति, तत्र परिणामरूपा क्रिया दृश्यते, परन्तु अव्यक्तं यद् भवति तत् निष्क्रियं भवति। इदानीं वक्तुं शक्यते यत् प्रकृतौ परिणामः दृश्यते किल? आम्, परिणामः दृश्यते, परन्तु परिस्पन्दः न दृश्यते, अतः परिस्पन्दरूपक्रियाभावात् निष्क्रियत्वम् उच्यते। व्यक्ते तु परिणामः अपि अस्ति, परिस्पन्दः अपि अस्ति।
इदानीं व्यक्तम् अनेकं, तत्र अस्माभिः उक्तं यत् त्रयोविंशतिः तत्त्वानि व्यक्तरूपाणि सन्ति, अनेकानि तानि, परन्तु अव्यक्तं प्रकृतिः एकमेव। किञ्च किञ्च व्यक्तं यद् भवति तत् कारणम् आश्रित्य तिष्ठति। त्रयोविंशतिः तत्त्वानि कारणरूपां प्रकृतिम् आश्रित्य तिष्ठति, परन्तु प्रकृतिः अव्यक्तं न कमपि आश्रित्य तिष्ठति। किञ्च व्यक्तं यद् भवति तत् लिङ्गं भवति, तत् प्रकृतिम् अनुमापयति। व्यक्तानि यानि सन्ति तान् वीक्ष्य प्रकृतेः अस्तित्वं ज्ञातुं शक्यते, परन्तु अव्यक्ता या प्रकृतिः तत् लिङ्गं न भवति, तत् अलिङ्गं भवति। यद्यपि सः पुरुषम् अनुमापयति, परन्तु तद् व्यक्तं किमपि नानुमापयति। इदानीं व्यक्तं यत् तत्त्वमस्ति तत् सावयवं भवति, तत्र अवयवाः भवन्ति, परन्तु प्रकृतिरूपं यत् तत्त्वं तत्र अवयवाः न सन्ति। इदानीं वक्तुं शक्यते यत् सत्त्वं रजः तमः एते अवयवभूताः किल? न, एते अवयवभूताः नास्ति, अत्र संयोगः नास्ति। कुतः? संयोगः नाम अप्राप्तपूर्विका प्राप्ति। इदानीं मम हस्तं वर्तते, पुस्तकं वर्तते, हस्तेन सह पुस्तकस्य पूर्वं संयोगः नासीत्, इदानीं संयोगः जातः, अतः अयम् अप्राप्तपूर्वकः संयोगः। इदानीं सत्त्वं रजः तमः अत्र यः संयोगः उच्यते, अत्र संयोगः न भवति, यथा तत्र अप्राप्तपूर्विका प्राप्तिः नास्ति, गुणत्रयं नित्यं भवति, अतः निरवयवम् इति वक्तुं शक्यते। प्रकृतिः निरवयवरूपेण अङ्गीक्रियते। किञ्च व्यक्तं भवति परतन्त्रं, प्रकृति सापेक्षम्, अव्यक्तं भवति स्वतन्त्रम्। एवं व्यक्ताव्यक्तयोः वैधर्म्यमस्ति, किञ्च व्यक्ताव्यक्तयोः साधर्म्यमपि अस्ति। पूर्वस्मिन् वर्गे अस्माभिः आलोचितं यत् त्रिगुणम्, अविवेकी, विषयः, सामान्यम्, अचेतनं, प्रसवधर्मी च। इदानीम् अस्माकं समयः समाप्तः, अतः अस्मिन् विषये आगामिनि वर्गे वयम् आलोचनं कुर्मः। धन्यवादाः सर्वेभ्यः। NIOS संघमध्ये ये सन्ति तेभ्यः धन्यवादाः, मम कृते एतम् अवसरं कल्पितवान् इति। एवं सर्वेभ्यः छात्रेभ्यः छात्राभ्यश्च धन्यवादाः, ते सावधानं श्रुतवन्तः इति। एवं अस्माकम् अद्यतनीयं यद् आलोचनं तदत्रैव समाप्यते। आगामिनि वर्गे सत्कार्यवाद, साङ्ख्यदर्शने रुचिकरः यः सत्कार्यवादः, तस्मिन् विषये वयं सानन्दम् आलोचनं कुर्मः। सर्वे स्वस्थाः तिष्ठन्तु। धन्यवादाः।